नमो नमः। पत्राचारद्वारा संस्कृतम् इति पाठ्यक्रमस्य प्रवेशः इति पुस्तकस्य अनुशिक्षणे भवतां स्वागतम्। अद्य वयं समयः इति विषयं पठामः। मित्राणि, समयपठनात् पूर्वं समयसम्बन्धिनी शब्दावलिः निश्चयेन ज्ञातव्या भवति। अधुना वयं समयसम्बन्धिनीं शब्दावलीं पठामः। सर्वप्रथमं तु 1 तः 12 पर्यन्तं संख्यायाः ज्ञानम् आवश्यकम् अस्ति। 1, 2, 3, 4, 5, 6, 7, 8, 9, 10, 11, 12 इति। एताभिः संख्याभिः सह समयबोधकः शब्दः अवश्यमेव योजनीयः भवति। समयबोधकशब्दः अस्ति वादनम् इति। यदा वयं समयबोधकशब्दं योजयामः तदा एवं भवति। पश्यन्तु अत्र 1 वादनं, 2 वादनं, 3 वादनं, 4 वादनं, 5 वादनं, 6 वादनं, 7 वादनं, 8 वादनं, 9 वादनं, 10 वादनं, 11 वादनं, 12 वादनम् इति। समयबोधकशब्दस्य प्रयोगः पृथक् कदापि न करणीयः। यथा 1 वादनं, 2 वादनम् इति उच्चारणं तु दोषाय भवति। अतः एवं विभज्य कदापि न लेखनीयम्। 1 वादनं, 2 वादनम् इति मिलित्वा एव लेखनीयम्। अधुना समयसूचकान् प्रमुखान् शब्दान् पठामः। पश्यन्तु अत्र समयः, समय, निमेषः, मिनट्, होरा, घण्टा, सपादहोरा, सवाघण्टा, सार्धहोरा, आधा घण्टा, पादोनहोरा, पौनाघण्टा, अधिक, अधिक, ऊना, न्यून इत्येते शब्दाः विशेषतया स्मरणीयाः भवद्भिः। अत्र घटी अस्ति। समयः अस्ति 5 वादनम् इति। अधुना प्रश्नोत्तरमाध्यमेन समयं पठामः। कः समयः? 5 वादनम्। अधुना पश्यन्तु, घट्यां समयः 6 वादनम् इति अस्ति। अहं प्रश्नं पृच्छामि। भवन्तः घटीं दृष्ट्वा उत्तरं वदन्तु। कः समयः? 6 वादनम्। पश्यन्तु, अत्र घट्यां समयः 7 वादनम् इति अस्ति। अहं प्रश्नं पृच्छामि। भवन्तः घटीं दृष्ट्वा उत्तरं वदन्तु। कः समयः? 7 वादनम्। अधुना अहं केवलं घट्यां समयं दर्शयामि, अपि च प्रश्नं पृच्छामि। भवन्तः घट्यां समयं दृष्ट्वा उत्तरं वदन्तु। कः समयः? 8 वादनम्। इदानीं पश्यन्तु, कः समयः? 11 वादनम्। इदानीं पश्यन्तु, कः समयः? 12 वादनम्। इदानीं पश्यन्तु, कः समयः? 1 वादनम्। इदानीं पश्यन्तु, कः समयः? 2 वादनम्। इदानीं पश्यन्तु, कः समयः? 3 वादनम्। शोभनम्। भवद्भिः सम्यक् उत्तरं दत्तम्। मित्राणि, समयः कदापि एकस्मिन् स्थाने स्थिरः न भवति। घट्याः सूची
सर्वदा स्थानं परिवर्तयति। तदा एकवादनं, द्विवादनम् इति कथनं तु दोषाय भविष्यति। पश्यन्तु, अत्र घट्यां 5 जातमस्ति। 15 निमेषाः इतोपि सन्ति। अस्य उच्चारणं भवति सपादपञ्चवादनम् इति। कः समयः? सपादपञ्चवादनम्। अधुना पश्यन्तु, कः समयः? सपादसप्तवादनम्। कः समयः? सपाद-अष्टवादनम्। कः समयः? सपाद-नववादनम्। एवमेव सपाद-एकवादनम् इति भवति। यदा 30 निमेषाः अधिकाः भवन्ति तदा सार्ध इत्यस्य प्रयोगः भवति। यथा सार्धषड्वादनम्, सार्धद्वादशवादनम् इति। अधुना अहं घटीं दर्शयामि। भवन्तः घटीं दृष्ट्वा समयं वदन्तु। कः समयः? सार्धद्विवादनम्। अधुना पश्यन्तु, कः समयः? सार्धचतुर्वादनम्। कदाचित् घट्यां 45 निमेषाः अधिकाः भवन्ति। तदा पादोन इति शब्दं योजयित्वा समयस्य उच्चारणं भवति। यथा पादोनसप्तवादनम्, पादोननववादनम्, पादोन-एकवादनम् इति। अधुना अभ्यासं कुर्मः। अहं घट्यां समयं दर्शयामि। भवन्तः घटीं दृष्ट्वा समयं वदन्तु। कः समयः? पादोन-त्रिवादनम्। कः समयः? पादोन-षड्वादनम् इति। एवमेव कदाचित् 5 निमेषाः, 10 निमेषाः वा न्यूनाः भवन्ति। तदा ऊन इति शब्दस्य प्रयोगः भवति। यथा पञ्चोनचतुर्वादनम्, दशोनत्रिवादनम्, पञ्चोनदशवादनम्, दशोनदशवादनम् इति। अधुना अभ्यासं कुर्मः। अहं घट्यां समयं दर्शयामि। भवन्तः घटीं दृष्ट्वा समयं वदन्तु। कः समयः? पञ्चोनसप्तवादनम्। कः समयः? दशोन-अष्टवादनम्। कदाचित् 5 निमेषाः, 10 निमेषाः वा अग्रे भवन्ति। तदा अधिक इति शब्दस्य प्रयोगः भवति। यथा पञ्चाधिकैकवादनम्, दशाधिकद्विवादनम्, दशाधिकपञ्चवादनम् इति। अधुना अभ्यासार्थं घट्याः प्रयोगं कुर्मः। अहं कः समयः इति पृच्छामि। भवन्तः घटीं दृष्ट्वा समयं वदन्तु। कः समयः? दशाधिकद्विवादनम्। कः समयः? पञ्चाधिकनववादनम्। एवमेव भवन्तः समयस्य शुद्धोच्चारणं कर्तुं शक्नुवन्ति। समयज्ञानम् इति विषयः समाप्तः। श्वः आगमिष्यति किम्? आम्, आगमिष्यामि। श्वः कस्मिन् समये आगमिष्यति? श्वः अहं 5 वादने आगमिष्यामि। श्वः भवान् 3:30 एव आगच्छतु। अहं 3:30 न आगन्तुं शक्नोमि, यतोहि पादोन-चतुर्वादने मम ग्रामात् यानम् आगमिष्यति। तत् यानम् अत्र सपादचतुर्वादने प्राप्नोति किम्? आम्, प्राप्नोति। श्वः सपादचतुर्वादने कक्षाम् आगच्छतु। अस्तु, पुनः मिलामः। भवतु तावत् शुभमङ्गलम्। धन्यवादः।